श्री गुरुभ्यो नमः हरि ओम। श्री गरुड़ का वचन। अमृत कलश हस्तम कांति संपूर्ण देहम सकल विबुद वंद्यम वेद शासैरचिन्त्यम विविध विमल पक्षैतूयमानण्डकोशम सकल विष विनाशम चिंतये पक्षिराजम उद्दानं गरुड पातु ललाटं विनतात्मजः नयने कश्यप पातु भ्रूभुजगनाशनः खर्णौ पातु सुपर्णो मे कपोलं विहगादिपः नासिकां पातु मे तार्क्ष्यखरुत्मान् वदनं मम रसनां पातु वेदात्मा दशनां दैत्यसूदनः ओष्टौ विष्णुरतः पातु चिबुकं चारुणानुजः खण्डं विषहरः पातु भुजौ मे भोगिभूषणः कक्षौ मे गजबुक् पातु खरौ कच्छपभोजनः अङ्गुलीं रक्षजित् पातु नकान् मे नकरायुधः वक्षपातेन्दुवदन हृदयं केशपद्वजः मद्यं पातु च यज्ञाङ्गज्ञाभिं नारायणप्रियः खटिं पातु महावेगः शक्रजेता च शक्तिनः गुह्यं पातु महाप्राज्ञ पाश्वौ मे पक्षिणां प्रभुः ऊरु चाष्टभुज पातु जानुनी शङ्खचक्रद्रूक् वक्रनाश सधा जङ्गे चरणं सुरपूजितः सर्वाङ्गामृतान् गो मे पातु भक्तजनप्रियः पूर्वत पातु मे वीर पश्चात् पातु महाबलः दक्षिणं पातु पार्श्वं मे महाकायौ विभीषणः पार्श्वं उत्तम और्यग्र पातुर्त्वं पन्नघाशनः अदस्ता अमृताहत्त पातु सर्वत्र सर्वदा इति तं कवचं गौरी समस्त विषनाशनम् अग्निस्तम्भं जलस्तम्भं सेनास्तम्भविदायकम् आध्यात्मिकं चादिदैवम् आदिभौतिकमेव च यदृच्छस्मरणादस्य क्षणाद्येव विनश्यति महापापप्रशमनम् उपपातकनाशनम् क्षेत्रप्रसादजनकम् पित्तज्वरविनाशनम् महादारिद्र्यशमनम् ब्रह्मज्ञानप्रदायकम् अणिमादिमहासिद्धिविदानचतुरं नृणाम् खलिदोषप्रशमनम् खलौ कुशलदायकम् अन्नं च षड्रसोपेतं लभ्यते जपता सदा श्रुत्वैवं तार्क्ष्यकवचं मोदिता पार्वती शिवात् इति श्रीब्रह्माण्डपुराणे उमामहेश्वर संवादे श्री गरुडकवच स्तोत्रम् संपूर्णम्।
హరి ఓం తత్ సత్.